लिब्रियोफिस इम्प्रेस् परिचयः इत्यस्मिन् पाठे स्वागतम्। पाठेऽस्मिन् पठामः लिब्रियोफिस इम्प्रेस् परिचयम्, इम्प्रेस् मध्ये विविध टूलबार्स, नूतन प्रस्तुतिः कथं निर्मातव्या, एमएस पावरपॉइंट प्रस्तुतित्वेन कथं रक्ष्यम्, एमएस पावरपॉइंट प्रस्तुतिः कथम् उद्घाट्या, इम्प्रेस् मध्ये पीडीएफ प्रलेखत्वेन निर्यातनं कथम् इति। लिब्रियोफिस इम्प्रेस् लिब्रियोफिस सम्पुटस्य प्रस्तुति व्यवस्थापकः अस्ति। प्रभावी प्रस्तुतीः निर्मातुम् इदम् उपयुज्यते। इदं माइक्रोसॉफ्ट ऑफिस पावरपॉइंट इति अनेन समम्। लिब्रियोफिस इम्प्रेस् इति मुक्तप्रभवः निःशुल्कम् उपयोक्तुं वितरितुं च स्वायत्त तन्त्रांशः अस्ति। लिब्रियोफिस सम्पुटस्य प्रारम्भार्थं भवान् ऑपरेटिंग सिस्टम् त्वेन माइक्रोसॉफ्ट विंडोज 2000 तस्य प्रगत संस्करणं च यथा एमएस विंडोज एक्सपी अथवा एमएस विंडोज 7 अथवा GNU लिनक्स उपयोक्तुं शक्नोति। अत्र वयं ऑपरेटिंग सिस्टम् त्वेन उबुन्तु लिनक्स संस्करणं 10.4, लिब्रियोफिस सम्पुट संस्करणं 334 च उपयुञ्ज्महे। भवत् समीपे लिब्रियोफिस सम्पुटं संस्थापितं नास्ति चेत् सिनेप्टिक् पैकेज मैनेजर उपयुज्य इम्प्रेस् संस्थापयितुं शक्यम्। सिनेप्टिक् पैकेज मैनेजर इत्यस्य अधिकज्ञानार्थं कृपया एतत् जालपुटे उबुन्तु लिनक्स ट्यूटोरियल्स् पश्यतु। एतत् जालपुटस्थाः सूचनाः अनुसृत्य च लिब्रियोफिस सम्पुटम् अवारोपयतु। लिब्रियोफिस सम्पुटस्य प्रथम पाठे सविवरणं सूचनाः उपलभ्यन्ते। स्मरतु, संस्थापन समये इम्प्रेस् संस्थापयितुं कम्प्लीट पर्यायं चिनोतु। यदि भवता आदावेव लिब्रियोफिस सम्पुटं संस्थापितं तर्हि पटलस्य उपरितन वामकोणे एप्लिकेशन्स् पर्यायं नुदित्वा ततः च ऑफिस ततः च लिब्रियोफिस पर्यायं नुदित्वा भवान् लिब्रियोफिस इम्प्रेस् प्राप्स्यति। विविध लिब्रियोफिस अङ्गैः सह नूतन संवादपिटकः उद्घटति। लिब्रियोफिस इम्प्रेस् प्रति गन्तुं प्रेजेन्टेशन् अङ्गं नुदतु। नूतन संवादपिटके क्रिएट इत्यत्र नुदतु। इदं मुख्ये इम्प्रेस् गवाक्षे एकं रिक्तं प्रलेखम् उद्घाटयेत्। अधुना इम्प्रेस् गवाक्षस्य मुख्याङ्गानां विषये पठामः। इम्प्रेस् गवाक्षस्य विविध टूलबार्स सन्ति यथा टाइटल बार, मेनु बार, स्टैण्डर्ड् टूलबार, फॉर्मेटिंग बार, स्टेटस् बार च। वयं पाठ प्रगतिगुणं टूलबार विषये अधिकं पठामः। अधुना वयं अस्माकं प्रथम प्रस्तुतिं कर्तुं सिद्धाः। अधुना सञ्चिकां पिदधातु। तन्निमित्तं गच्छामः एप्लिकेशन्स्, ऑफिस नुदामः, ततः लिब्रियोफिस इम्प्रेस् नुदामः। फ्रॉम् टेम्प्लेट इत्यत्र नुदतु। रिकमेण्डेशन ओफ अ स्ट्राटेजी चिनोतु। नेक्स्ट इत्यत्र नुदतु। सिलेक्ट अ स्लाइड डिजाइन ड्रॉप डाउन मध्ये प्रेजेन्टेशन् बैकग्राउण्ड्स् चिनोतु। ततः ब्लू बॉर्डर चिनोतु। सिलेक्ट एन् आउटपुट मीडियम् फील्ड मध्ये ओरिजिनल चिनोतु। नेक्स्ट पिञ्जं नुदतु। इदं सोपानम् अवसर्पिणी सन्धिं निर्मातुं भवति। सर्व पर्यायान् यथावत् स्थापयतु। नेक्स्ट इत्यत्र नुदतु। व्हाट इस् योर नमे क्षेत्रे भवान् स्वनाम अथवा संस्थानाम लेखितुं शक्नोति। अहं A1 सर्विसेस् टङ्कयामि। व्हाट इस् द सब्जेक्ट ओफ योर प्रेजेन्टेशन् क्षेत्रे बेनिफिट्स् ओफ ओपेन सोर्स इति टङ्कयतु। नेक्स्ट इत्यत्र नुदतु। इदं सोपानं प्रस्तुतिं वर्णयति। सर्व पर्यायाः उत्सर्गेण चीयन्ते। किमपि मा परिवर्तयतु। तानि प्रस्तुतये प्रतिरूपशीर्षकाणि सन्ति। क्रिएट नुदतु। अधुना लिब्रियोफिस इम्प्रेस् मध्ये भवता भवदीया प्रथम प्रस्तुतिः निर्मिता अस्ति। अधुना वयं पश्यामः प्रस्तुतिः कथं रक्ष्या इति। फाइल तथा च सवे नुदतु। सवे संवादपिटकः उद्घटेत्। वयं सैम्पल इम्प्रेस् त्वेन इमां सञ्चिकां रक्षामः। सवे पिञ्जं नुदामः च। लक्षयतु यत् एक्सटेन्शन् .odp इति अनेन सह इम्प्रेस् ओपेन डॉक्युमेंट फॉर्मेट् रक्षितं भवेत्। अधुना वयं सञ्चिकां पिदधामः। प्रस्तुतिं पिधातुं फाइल तथा च क्लोज़ नुदतु। अग्रे पठामः माइक्रोसॉफ्ट पावरपॉइंट प्रस्तुतित्वेन लिब्रियोफिस इम्प्रेस् प्रस्तुतिः कथं रक्ष्या इति। सैम्पल इम्प्रेस् प्रस्तुतिं पुनः उद्घाटयामः। फाइल तथा च ओपेन नुदतु। सैम्पल इम्प्रेस् चिनोतु च।
उत्सर्गेण लिब्रियोफिस इम्प्रेस् ओपेन डॉक्युमेंट फॉर्मेट् मध्ये प्रलेखान् रक्षति। माइक्रोसॉफ्ट पावरपॉइंट त्वेन प्रस्तुतिं रक्षितुं फिले तथा च सवे एस् नुदतु। सञ्चिका पर्यायेषु माइक्रोसॉफ्ट पावरपॉइंट चिनोतु। सञ्चिकां रक्षितुं स्थानं चिनोतु। सवे पिञ्जं नुदतु। कीप करेंट फॉर्मेट् पिञ्जं नुदतु। एषा सञ्चिका इदानीं पीपीटी त्वेन रक्षिता। एतां सञ्चिकां पिधातुं फिले तथा च क्लोज़ नुदाम। अग्रे वयं पश्याम लिब्रियोफिस इम्प्रेस् मध्ये माइक्रोसॉफ्ट पावरपॉइंट प्रस्तुति कथम् उद्घाट्या इति। फिले तथा च ओपेन नुदतु। इष्टां पीपीटी सञ्चिकां गवेषयतु। सञ्चिकां चिनोतु। ओपेन नुदतु। अन्ते वयं पठाम यत् पीडीएफ सञ्चिकायां लिब्रियोफिस इम्प्रेस् प्रस्तुति कथं निर्यातव्या इति। फिले तथा च एक्स्पोर्ट् एस् पीडीएफ नुदतु। पीडीएफ ऑप्शन्स् संवादपिटके अन्य सर्व पर्यायान् यथावत् स्थापयतु। एक्स्पोर्ट् पिञ्जं नुदतु च। फिले नमे क्षेत्रे सैम्पल इम्प्रेस् इति टङ्कयतु। सवे इन् फोल्डर क्षेत्रे यत्र भवान् सञ्चिकां रक्षितुम् इच्छति तत् स्थानं चिनोतु। सवे इत्यत्र नुदतु। प्रलेखः इदानीं पीडीएफ सञ्चिकात्वेन उत्पीठे रक्षितः। अत्र लिब्रियोफिस इम्प्रेस् विषयकं ट्यूटोरियल् समाप्यते। अस्माभिः पठितं संक्षेपेण लिब्रियोफिस इम्प्रेस् परिचयः, इम्प्रेस् मध्ये विविध टूलबार्स, नूतन प्रस्तुतिः कथं निर्मातव्या, एमएस पावरपॉइंट प्रस्तुतित्वेन कथं रक्ष्यम्, एमएस पावरपॉइंट प्रस्तुतिः कथम् उद्घाट्या, इम्प्रेस् मध्ये पीडीएफ प्रलेखत्वेन निर्यातनं कथम् इति। व्यापिका परीक्षा। नूतन प्रलेखम् उद्घाटयतु। प्रथम अवसर्पिण्यां किञ्चित् लिखतु। एमएस पावरपॉइंट प्रलेखत्वेन तं रक्षतु, पिदधातु च। अस्माभिः दृष्टां सञ्चिकां पुनः उद्घाटयतु। अधस्तनसन्धाने उपलब्धं चलच्चित्रं पश्यतु। इदं स्पोकेन ट्यूटोरियल् प्रकल्पं संक्षेपयति। यदि भवत्सविधे उत्तमं बैण्डविड्थ नास्ति तर्हि अवारोप्य तद् द्रष्टुं शक्यम्। स्पोकेन ट्यूटोरियल् प्रकल्पगणः स्पोकेन ट्यूटोरियल्स् उपयुज्य कार्यशालाः आयोजयति। ऑनलाइन परीक्षाम् उत्तीर्णेभ्यः प्रमाणपत्रम् अपि ददाति। कृपया अधिकज्ञानार्थं contact@spoken-tutorial.org संपर्कं करोतु। स्पोकेन ट्यूटोरियल् इति तल्क् तो a टीचर प्रकल्पभागः। असौ नेशनल मिशन ओन् एजुकेशन थ्रौघ आईसीटी म्हृद् भारतसर्वकारेण साहाय्यीकृतः। अस्य अधिकज्ञानं spoken-tutorial.org/nmeict-intro इत्यत्र उपलभ्यते। एतत् पाठार्थं घाग नन्दिन्या योगदानं कृतम्। संपर्कार्थं धन्यवादाः।